तस्मत् श्री चरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधौ वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीं काललक्षणं पश्यामः। गीतायां कृष्णेन उक्तं कालः कलयतामहम् इति। तदा अन्यः श्लोकः वर्तते, कलनात् सर्वभूतानां सकालः परिकीर्तितः इति। तस्य अर्थः किं भवति? समस्त उत्पन्नपदार्थान् अनेन परिगण्यते इति कालः। स कालः कीदृशः, कथं सिद्ध्यति इति पश्यामः। कालसिद्ध्यर्थं ग्रन्थकारेण प्रमाणद्वयम् उक्तं। लक्षणप्रमाणाभ्यां खलु वस्तुसिद्धिः भवति। प्रथमा किम् उच्यते? आश्रयरूपेण कालस्य सिद्धिः। द्वितीयं परत्वापरत्वरूपेण परत्वापरत्वबुद्ध्या कथं कालं सिद्ध्यति इति ग्रन्थकारेण उक्तमासीत्। इदानीं पश्यामः। जन्यानां जनकः कालः, जगताम् आश्रयो मतः, परापरत्वधीहेतुः क्षणादिः स्यात् उपादितः इत्युक्तम्। यद्यपि कालम् एवम् उक्तं, तदा समस्त उत्पन्नकारणपदार्थानाम् आयुः अनेन परिगण्यते इत्येव उक्तम् आसीत्। तदपि अत्र निमित्तकारणमेव कालः। कालिकत्वावच्छिन्न कालिकसम्बन्धावच्छिन्न कार्यत्वावच्छिन्न कार्यतानिरूपकः। तादात्म्यसम्बन्धावच्छिन्ना या अधिकरणता, तादृश अधिकरणतया निमित्तकारणत्वमेव कालत्वं भवति इति तत्र उक्तम् आसीत्। कार्यसाधारणं प्रति कारणं साधारणकारणं भवति, किन्तु साधारणकारणेषु केवलं कालः एव वा इत्युक्ते न इत्येव वक्तव्यम्। अतः एव कार्यत्वावच्छिन्नकालिकसम्बन्धावच्छिन्नकार्यता तादात्म्यसम्बन्धावच्छिन्नकारणता अन्यत्र कुत्र वर्तते वा चेत् न, कालस्यैव स्वभावः वर्तते। अतः एवम् अत्र स्वीक्रियते। तदा आश्रयता, जन्यपदार्थानां सर्वेषाम् आश्रयता सिद्ध्यति इति कारणेन जगताम् आश्रयः। जगति यावन्तः पदार्थाः उत्पन्नाः, सर्वेषामपि आश्रयः आधारीभूतः अधिकरणरूपेण निमित्तकारणरूपेण वर्तते इति कारणात् कालः जनकः अपि भवति, जन्यानां जनकः अपि भवति, जगताम् आश्रयः अपि भवति। तेन कालः कथं सिद्ध्यति इत्युक्ते, इदानीं घटः, एतस्मिन् काले घटः, तदानीं न घटः इत्यादि प्रयोगः तु वर्तते एव खलु। तदा इत्यादि प्रयोगः वर्तते चेत् अयम् इदानीं घटः इत्युक्ते अत्र इदानीं, तदानीम्, अस्मिन् देशे, एतस्मिन् वादने इत्यादि प्रतीतयः तु भवन्ति एव। ताः प्रतीतयः किम् अनुसृत्य एवं भवन्ति इत्युक्ते, तत्र कालम् अनुसृत्य एव कालस्य तु एतावता सिद्धिः नास्ति। तथा कालस्य सिद्धिः कथं भवति इत्युक्ते सूर्यपरिस्पन्दः, तदेव उच्यते। प्रमाणान्तरम् अत्र सूर्यपरिस्पन्दादिकं यदा विषयीकरोति, इदानीं घटः इत्यादि सूर्यपरिस्पन्दादिकम् इत्युक्ते सूर्यक्रिया गतिः, सूर्यक्रिया अतः तेषां तत्र किं कर्तव्यं भवति? तत्र यदा एकः द्रव्यम् अपेक्षते, तत्र किमर्थम् इत्युक्ते तत्र स्वाश्रयतपनसंयुक्तद्रव्यसंयुक्तत्वम् इति उच्यते। स्वाश्रयम् इत्युक्ते तत्र स्व इत्युक्ते तत्र किं भवति? स्वं सूर्यक्रिया भवति, तत्र आश्रयः तपनः सूर्यः भवति, तेन संयुक्तः द्रव्यः भवति, तेन संयुक्तः विषयः भवति। तदा स्वाश्रय सूर्यस्पन्दादिकं सूर्यगतिम् आश्रयीकृत्य यदा वयं वदामः, तत्र सम्बन्धः कः भवेत्? यदि सूर्यगतिः अस्ति, घटः पृथ्वीतले अस्ति, तयोः संयोगः वर्तते वा? संयोगसम्बन्धः इत्युक्ते तत्र तयोः संयोगसम्बन्धः नास्ति। या घटस्य सूर्यक्रिया समवायिकारणं वा इत्युक्ते न समवायिकारणम् अस्ति। यदि तयोर्मध्ये स्वरूपसम्बन्धः वर्तते वा इत्युक्ते कोऽपि नास्ति। अतः एव तत्र एकः सम्बन्धः भवेत् विषयैः सूर्येण च, तत्र सूर्यक्रियया च सम्बन्धः भवेत्। तत् सम्बन्धः भवेत् चेत् तदर्थम् एकं द्रव्यम् अपेक्षते।
किं तद्द्रव्यं? तद्द्रव्यं तु सर्वत्र विद्यमानं द्रव्यमेव भवेत् इत्युक्ते आकाशः भवतु इति केचन, किमर्थम् आत्मा भवतु इति केचन, किमर्थं दिशि एव स्यात् इति केचन। एवम् यदा आत्मानं स्वीकुर्मः, या दिशां स्वीकुर्मः, या तत्र आकाशं स्वीकुर्मः, विभुपदार्थाः एव यद्यपि स्वीकुर्मः, तत्र तेषां इष्टतया केचन आकाशं स्वीकुर्वन्ति, केचन तत्र दिशां स्वीकुर्वन्ति, केचन आत्मानं स्वीकुर्वन्ति। तत्र तु अनुगतः धर्मः न स्यात्। अतः अनुगतता नास्ति इति विनिगमनविरहात् तत्र कालः इति तत्र एकः द्रव्यः तत्र स्वीक्रियते। इदानीं पूर्वपक्षः वदति, भवान् विनिगमनविरहात् यदा आकाशं नास्ति, तदा दिक् नास्ति, तदा आत्मा नास्ति, विनिगमनविरहात् एतत्त्रयम् उक्तं खलु। अहम् कालः अपि स्वीकृत्य चतुर्षु विनिगमनविरहात् इति वदामि चेत् किं भवेत् इति। तथा तु कर्तुं न शक्यते। यत्र क्लुप्तेष्वेव विनिगमनविरहः वर्तते, यदा विनिगमनविरहात् किञ्चित् सिद्ध्यति, तस्य सिद्धे तु पुनः विनिगमनविरहः कल्पना तु न कल्पनीयम् इति नियमः तत्र वर्तते। अतः तत्र न कल्पते। एवं रीत्या आश्रयतया तत्र कालः सिद्ध्यति। अन्यत् परापरत्वधीहेतुः। यद्यपि परापरत्वं दैशिकमपि वर्तते, कालिकमपि वर्तते, अत्र कालनिरूपणस्थले कालिकमेव स्वीकुर्मः वयं। पर अपरत्वं। कालिके परत्वं नाम किं? ज्येष्ठत्वम्। अपरत्वं नाम कनिष्ठत्वं। यदि कनिष्ठत्वम् अपरत्वं, ज्येष्ठत्वं परत्वम् इति प्रतीतिः। तत्र असाधारणनिमित्तकारणं किं भवति? अत्रापि कालः एव भवति। कालव्याप्य ज्येष्ठत्वादि धर्मावच्छिन्न कार्यता निरूपित कारणतावान् भवति कालः। अत्रापि कालिकपरत्वापरत्वे असमवायिकारणसंयोगजन्ये भावत्वे सति कार्यत्वात् घटवत् इति तत्र अनुमानः अपि स्वीक्रियते। यदा कालिकपरत्वापरत्वे इति पक्षे भवति, असमवायिकारणसंयोगजन्ये इति साधनीयं भवति, तदा किं भवति? तयोः भावत्वे सति कार्यत्वात् इति हेतुः तत्र स्वीक्रियते। घटवत् इति दृष्टान्तमपि दर्शयति। तयोः असमवायिकारणं तु कालः अथ च पिण्डः, कालः अथ च पिण्डः, तयोः संयोगः, तत् संयोगाश्रयः एव कालः। परत्वापरत्व समवायिकारण संयोग आश्रयते अपि एवं कालस्य सिद्धिः भवति। कालः तु तदनन्तरं भवति। न एकस्य कालस्य सिद्धौ क्षणदिनमासवर्षादिसमयभेदः न स्यात् इत्यतः क्षणादिः स्यात् उपादितः इति। कालः तु एकः अपि उपाधिभेदात् क्षणादिव्यवहारविषयः। कालः तु एकः एव इत्येव भवता उक्तं। कदानीम् अस्मिन् वादने तस्मिन् समये एतत् सर्वं कथं प्रतीतयः कथं भवति इत्युक्ते तत्र उपाधिभेदेन कालः उपाधिभेदेन तत्र क्षणादिव्यवहारः क्रियते। यदा अस्माकं परमाणुः अतिसूक्ष्मतमः भवति, अत्रापि काले क्षणम् इत्युक्ते अतिसूक्ष्मः। क्षणादपेक्षया सूक्ष्मम् अन्यद् नास्ति इति तत्र क्षणः स्वीक्रियते। तत्र क्षणादिव्यवहारः पञ्चक्षणपर्यन्तम् एकः व्यवहारः तत्र चलति। तत् इदानीं वयं पश्यामः। उपाधिस्तु स्वजन्य एतदेव उपाधिस्तु स्वजन्यविभागप्रागभावावच्छिन्नं कर्म, पूर्वसंयोगनासावच्छिन्न विभागः वा, पूर्वसंयोगनासावच्छिन्न संयोगानन्तरं तदनन्तरं क्षणव्यवहारः न स्यादिति दाच्यं कर्मान्तरस्यापि सत्त्वात् इति। महाप्रलये क्षणादिव्यवहारः यद्यस्ति ग्रन्थकारस्य अभीष्टं नास्ति, यदि अस्ति ध्वंसेनैव उपपादनीयः इति। दिनादिव्यवहारस्तु तत्तत्क्षणकूटैः इति कालस्य एकं व्यवस्थापनम्। अतः क्षणादिव्यवहारः इदानीं पश्यामः।
क्षणविभागः क्षणः पञ्चक्षणविभागः तत्र दर्शितं भवति यदा अस्माभिः पठितमेव क्रिया क्रियातः विभागः विभागात् तदा पूर्वदेशसंयोगनाशः अनन्तरं तत्र उत्तरदेशसंयोगः क्रियानाशः इति तत्र अस्माभिः दृष्टमेव अस्ति प्रथमक्षण उपाधिः कः भवति क्रिया भवति मूर्तद्रव्यनिष्ठक्रिया भवति स्वजन्यविभागप्रागभावचिह्नकर्म स्वजन्य तत्र क्रियाया जन्य विभागः अग्रिमक्षणे भवति तस्य विभागस्य प्रागभावस्थितिः यथा कर्म अत्र अवच्छिन्न अवच्छिन्न इति पदं दत्तम् अवच्छिन्नः इत्युक्ते अत्र अवच्छिन्नः नास्ति विशिष्टः इत्येव अर्थः स्वीकरणीयः भवति द्वितीयक्षण उपाधिः किं भवति पूर्वसंयोग अवच्छिन्न विभागः विभागः खलु द्वितीयः क्रियातः विभागः भवति पूर्वसंयोगविशिष्टविभागः अस्मिन् विभागे पूर्वसंयोगविशिष्टः इदानीं विभागः भवति स्वजन्यविभागनाश्यपूर्वं विभागात् पूर्वं संयोगविशिष्टस्वजन्यविभागः यदि विभागः न अभूत् तदा संयोगविशिष्टः तादृशस्वजन्यविभागः द्वितीयक्षण उपाधिः भवति तृतीयक्षण उपाधिः कथं भवति पूर्वसंयोगनाश अवच्छिन्न उत्तरसंयोगप्रागभाव पूर्वसंयोगस्य नाशः भवति विभागः इत्युक्ते नाशः भवति खलु पूर्वदेशसंयोगनाशः भवति तादृशविशिष्टः उत्तरसंयोगः यदा अग्रिमक्षणे भवति तस्य प्रागभावः अपि अत्र वर्तते उत्तरसंयोगस्य प्रागभावः अपि वर्तते पूर्वसंयोगनाशः अपि अस्मिन् क्षणे वर्तते इति चतुर्थक्षण उपाधिः किं भवति उत्तरदेशसंयोग अवच्छिन्नकर्म तदर्थम् उत्तरदेशवर्ती संयोगविशिष्टः उत्तरदेशेन संयुक्तः क्रिया तद्भवति पञ्चमक्षणस्य ग्रन्थकारेण किञ्चित् नोक्तम् इति चेत् पञ्चमक्षणे क्रियानाशः एव भवति तदनन्तरं कर्मान्तरस्य प्रारम्भः एवं क्रियायाः आरम्भः भवति एतदेव तत्र भवति तत्र अस्ति तदा सति सम्यक् अस्ति भवतु किन्तु महाप्रलये कदा भवति यदा तत्र कार्यमपि न स्यात् किञ्चिदपि न स्यात् तदा कालः कदा परिगण्यते इत्युक्ते तत्र कालं परिगणयितुं न कोऽपि वर्तते इति ग्रन्थकारस्य अभिप्रायः स्यात् अतः यदि एकः अस्ति चेत् तत्रस्थध्वंसेनैव क्षण उपाधिः तत्र ध्वंसः वर्तते खलु महाप्रलये सर्वस्य ध्वंसः एव भवति तदाधारे कृत्वा तत्र कालस्य निर्णयं कर्तव्यम् इति उक्तमस्ति तत्र एतत् कालस्य लक्षणं भवति तदेव दूरान्तिकधीहेतुः एका नित्या निगुच्यते उपाधिभेदादेकापि प्राच्यादिव्यवहारभाक् उच्यते दिशं निरूपयति दूरान्तिकेति यदा कालिकपरत्वापरत्वे ज्येष्ठं कनिष्ठम् इत्युक्तं खलु तथैव अत्रापि दूरम् अन्तिकं दूरं परं भवति अन्तिकम् अपरं भवति यदि वदामः चेन्नैतः बेङ्गलूरुनगरः अन्तिके अस्ति चेन्नैनगरतः दिल्लीनगरः दूरतः अस्ति दिल्लीनगरः परः भवति बेङ्गलूरुनगरः अपरः भवति दूरत्वम् अन्तिकत्वं च एवं दैशिकं परत्वम् अपरत्वं बोध्यं तद्बुद्धेः असाधारणं बीजम् इत्युक्ते अत्रापि निमित्तकारणमेव असाधारणनिमित्तकारणं दिगेव यदा अस्माभिः तत्र काले उक्तं तदैव अत्रापि वक्तव्यं दैशिकपरत्वापरत्वे असमवायिकारणजन्ये एव अत्रापि भवति जन्यगुणत्वात् घटनिष्ठरूपवत् इति अनुमानमपि तत्र वर्तते दैशिकपरत्वापरत्वे तत्र पक्षः भवति असमवायिकारणजन्ये इति साधनीयं भवति जन्यगुणवत् इति तत्र हेतुः भवति घटनिष्ठरूपवत् इति तत्र दृष्टान्तः भवति यो जन्यगुणः सः सर्वोऽपि असमवायिकारणजन्यः यदा घटनिष्ठरूपजन्यगुणत्वात् इत्यपि अनुमानं यः जन्यगुणः भवति सः असमवायिकारणजन्यः एव इति तत्र उक्तम् अस्ति एवमेव यदि दिशा वस्तुनः संयोगः दिशा कस्मिन् दिशि वर्तते इति दिशावर्तुनः संयोगः एव मूर्तपिण्डात् यदा पृथिव्यां पिण्डः अस्ति यस्मिन् दिशि
तत्र वर्तते इति वस्तुनः संयोगः अस्माकं वर्तते तदैव परत्व अपरत्वयोः समवायकारणं यदा वयं यत्र स्मः तत्र दक्षिणदेशः इति वदामः अस्माकमपि दक्षिणदेशे वर्तमानस्य यः उत्तरदेशः भवेत् एवं भवेत् खलु तथैव एतत् तत्र किं भवति अस्माकं दैशिकविशेषणसम्बन्धावच्छिन्न अत्र यदा तत्र वयं कालिकसम्बन्धावच्छिन्न इति उक्तमासीत् खलु तदैव अत्रापि दैशिकविशेषणतया सम्बन्धः दैशिकविशेषणसम्बन्धावच्छिन्न तत्र कालिकत्वावच्छिन्न इति उक्तं दैशिकविशेषणसम्बन्धावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपिता तदा अत्र तादात्म्यसम्बन्धावच्छिन्न कार्यता अपि भवति इति संयोगः द्वयोर्मध्ये वक्तव्यम् अस्ति खलु अतः कार्ये द्वयोः संयोगः वर्तते खलु मूर्तपिण्डसंयोगः तत्र वर्तते खलु देशेन सह तत्र पिण्डसंयोगः वर्तते अतः एकः भवति किं भवति दैशिकविशेषणता सम्बन्धावच्छिन्न कार्यता भवति अन्यत् भवति तादात्म्यसम्बन्धावच्छिन्न कार्यता भवति तयोः निरूपिता का भवति तादात्म्यसम्बन्धावच्छिन्न तदपि किं भवति तादात्म्यसम्बन्धावच्छिन्न निमित्तकारणता एव अत्रापि भवति स एव दिक् इत्युच्यते यदि पृथिवी दिक्पिण्डापेक्षया यदि दिशः पिण्डः इति वदामः खलु पृथिवीपिण्डसंयोगः इति वदामः चेत् किं भवेत् इत्युक्ते दैशिकपरत्वापरत्वयोः उत्पत्तिः पृथिवी असंयुक्तपदार्थेष्वपि भवति इति कारणात् तत्र व्यभिचारः स्यात् अतः एवं न वक्तव्यः इति दूरान्तिकधिहेतुः एका नित्या दिगुच्यते ननु यदि एकैव दिक् तदा प्राची प्रतीची इत्यादि व्यवहारः कथम् उपपद्यते दिक् एकः चेत् प्राची प्रतीची इत्यादि व्यवहारः कथम् उत्पद्यते इत्युक्ते उपाधिभेदः अत्रापि उपाधिभेदात् एव यत् पुरुषस्य उदयगिरिः सन्निहितः यत् पुरुषः उदयगिरिसमीपे वर्तते सन्निहिता या दिक् तत्पुरुषस्य प्राची तद्दिक्केव प्राची दिक् इति कथ्यते एवं उदयगिरिसे व्यवहिता दिक् तत् व्यतिरेकः दिक् किं भवति तत् प्रतीची इत्युच्यते एवं यत् पुरुषस्य सुमेरुसन्निहिता या दिक् सा उदीची इति व्यवह्रियते तस्याः व्यतिरेकः यः दिक् अस्ति सा तु अवाची सर्वेषामपि वर्षाणां मेरुरुत्तरतः स्थितः इति सर्वेषु ग्रन्थेषु उक्तम् अस्ति अतः मेरुपर्वतसमीपे मेरुः उत्तरदिशे वर्तते इत्येव अस्माकम् आशयः अतः मेरुः उत्तरतः स्थितः अतः एवम् उपाधिभेदेन सन्ति दिक् एकः एव इति एकत्वव्यवस्थापनं तत्र आसीत् धन्यवादाः सर्वे सन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्